खड्गं चक्रगदेषु चापपरिखां शूलम्भुषुण्डीं शिरः शङ्खं सन्ददतीं करे श्रिनयनाम् सर्वाङ्गभूषाकृताम् नीलाश्मद्युतिमास्यपादशकाम् सेवे महाकालिकाम् यामस्तौ हरौ कमलरो हन्तुम् मधुम् कैटभम् अक्षस्रक्पर शृङ्गदेशु कुलिशम् पद्मम् धनुः पुण्डिकाम् दण्डम् शक्तिमसिं चर्म जलजम् घण्टां सुराभाजनम् शूलम् पाशसु दर्शने च ददतीं हस्तै प्रसन्नाननाम् सेवे शैलिभुमर्दिनीमि महालक्ष्मीं सरोज स्थिताम् घण्टा चक्रम् धनुः सायकम् हस्ताै ददीम् घनान्तीतांशुतुल्यप्रभाम् कौरी देहसमुद्भवान्त्र जगताम् आधारभूताम् महाम् पूर्वामत्र सरस्वतीमनुभजे शुम्भादि